शुक्लाम्बरधरं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्रीगणपतिसहस्रनामस्तोत्रम्। अस्य श्रीगणपतिसहस्रनाममहामन्त्रस्य गणकऋषिः निःसृत्गायत्री छन्दः गां बीजं गीं शक्तिः गूं कीलकं गं गणपतिर्देवता महाविघ्नप्रमुच्यते महादोषात् प्रमुच्यते। मम महाफलप्राप्त्यर्थे सर्वकार्यसिद्ध्यर्थे पूर्णफलसिद्ध्यर्थे जपपारायण अर्चनं करिष्ये। ध्यानम्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादकः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धिः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शालका संमितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो दुर्जयो जयः भूपतिर्भुवनानां च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणिः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मविप्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलपूषदन्तभित् उमाङ्गकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नदुष्टशमनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राभिवासो बिभ्राजिनूपुरः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो पालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्तः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिर्ध्वजी देवदेव स्मर प्राणदीपको वायुकीलकः विषश्चिद्वरदो नादोन्नादभिन्नबलाहकः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्रातो दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपजः शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारी गौरी सुखावहः उमां कमलजो
यशस्वी धार्मिको जेता प्रमतः प्रमदेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीभूर्गदो भूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यनित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधरो वह्निधामत्रयाश्रयः उन्नतप्रपदो गूढगुल्फसंवृत्तपार्ष्णिकः मीनजङ्गश्क्लिष्टजानुस्थूलो रुद्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गः सव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्लोष्टपल्लवः श्वेताम्बरधरः श्वेतमाल्याविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदेववरः शाङ्गी बीजपूरी गदाधरः शुभाङ्गो लोकसारङ्गः सुतं तुस्तं तु वर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः करस्ताम्रफलश्चूतकलिकाभृत्कुटारवान् पुष्करस्थः स्वर्णघटी पूर्णरत्नाम्बुवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः संवर्धितमहावृद्धिर्वृद्धिसिद्धिप्रवर्धनः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिकृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदद्रवः विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः तीव्रप्रसन्ननयनो ज्वालिनी पालितैकधृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डलः कामिनी कान्तवक्त्रश्री अधिष्ठितवसुन्दरः वसुधारामलो नादो महाशङ्खनिधिप्रियः नवद्वसुमती माली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशान्यमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक् ऐरावतादिसर्वाशावारणो वारणप्रियः वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः जया जय परिकरो विजया विजयावहः अजयार्चितपादाब्जो
गुरुराश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुर्गुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनीकामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताग्निकृतावासो मदघूर्णितलोचनः उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः सर्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथिरच्युतो अमृतमक्षरः अप्रतर्क्योक्षयो नाधारो अनामयो अमलः अमेयसिद्धिरद्वैतमघोरोऽग्निसमानगः अनाकारोऽग्निभूम्यग्निबलज्ञो व्यक्तलक्षणः आधारपीठमाधार आधाराधेयवर्जितः आकुकेतन आशापूर आकुमहारतः इक्षुसागरमध्यस्थ इक्षुपायसभक्षकः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमान श्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इन्दुप्रिय इडाभाग इडावानिन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतोत्थितः ईशानमौलिरीशान ईशानप्रियहीतिः येषाणात्रयकल्पान्त ईहा मात्रविवर्जितः उपेन्द्र उडुबृन्मौलिरुडुनाथकरप्रियः उन्नतासन उत्तुङ्ग उदारस्त्रिदशाग्रणीः ऊर्जस्वलूष्मलप्रद ऊहापोहदुरासदः ऋग्यजुस्सामनयन रुद्धिसिद्धिसमर्पकः ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिस्फुरद्विषाम् लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थ येन पीठकृतासनः ये जिदाखिल दैत्यश्रीरेहिताखिल संश्रयः ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावतसमाननः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौदत्य दुर्य औन्नत्यनिस्समः अङ्कुशस्सुरनागानमङ्कुशाकार संस्थितः अह समस्त विसर्गान्तपदेषु परिकीर्तितः कमण्डलुधर कल्पः कपर्दीकलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकार कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कदकः कटिसूत्रभृत् खर्वः खड्गप्रियः कान्तान्तस्थः कनिर्मलः खट्वाङ्गशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणयोगः नोगस्था गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतो गीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुणाभ्यस्तो गुरुगम्यो गुरोर्गुरुः खण्डागर्भरिकामाली
लक्षो लक्षप्रदो लक्षो लयस्थो लड्डुकप्रियः लास्यप्रियो लास्यपरो लाभ लोकविश्रुतः वरेण्यो वह्नि वदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतो मुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्मशमप्राप्य शम्भुशक्तिर्गणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शिखरीश्वरः षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम् सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः सिन्धूरितमहाकुम्भः सदसद्व्यक्तिदायकः साक्षीमुद्रमदनः स्वसंवेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकः
त्रिशक्तिशस्त्रिलोचनः चतुर्विधवचो वृत्तिः परिवृत्तिः पवर्तकः चतुर्मुखमयोपायश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थीतिथि सम्भवः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चाभरणवारितः पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्कर्कदूरः षट्कर्मा षड्गुणः षट्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तशक्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः सप्तच्छन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्दिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दो मोदमदः सप्तच्छन्दोमुखप्रभुः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृदष्टपत्राम्बुजासनः अष्टशक्तिसमानः श्रीरष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिकृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः अष्टश्रीरष्टसामः श्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनागमहानाथो नवनागविभूषितः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः द्वादशद्विदशाश्रादिदोर्दण्डास्त्रनिकेतनः त्रयोदशविधा भिन्नो विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दश